यस्य ज्ञानदया सिन्धोरगाधस्यानघावान् ते व्यदामक्षयो धीरा सश्रीयैतामृताः। पञ्चमः पाठः गतपाठः स्वर्गवर्गस्य दिग्वर्गस्य न, प्रथमकाण्डस्य दिग्वर्गस्य अस्माकं प्रयुक्तः। तत्र मेघस्य कानिचन नामानि पठितानि। अभ्रं मेघः वारिवाहः सनयज्ञोर्वलाहकः इति। इदानीं तावत् षष्ठः पाठः अस्माकं क्रमे आरभ्यते। तत्र अ, अग्रिमं पद्यं धाराधरो जलधरस्तडिस्मान् वारिरोम्बुधृत् घनजीमूत मुदिरजलमुग्धूनयोनयः इति एतानि नामानि अधुना पठ्यन्ते। फलकं दृश्यते खलु मन्ये। आं महोदय दृश्यते। तर्हि धाराधर अस्मिन् विषये किं कथयति। धाराणां धारा अर्थात् जलम्, जलस्य च धारा, एवं षष्ठी समासः। धरति इति धरः, धाराणां धरः, धाराधरः, एवं षष्ठी समासः। धाराः धरति इति तु विग्रहः कर्तुं न शक्यते, अन्यथा कर्मण्यण् इत्यनेन अणि धाराधारः इति अनिष्टः प्रयोगः स्यात्। अतः षष्ठी समासः आश्रीयते धरः इति आदौ निर्माय। अतः धाराणां धरः इत्येव उच्यते। धाराधरोऽसि मेघयोः इति कुत्र मेदिनीकोशे किम् पश्यामः एकवारं पाठभेदं पश्यन्। हम्म, आम्, धारा एकक्षणं। मेदिनीकोशस्य एव एषा पङ्क्तिः। सम्यक्। ततः अग्रे किं कथयति। जलधरतोयधरादीनामप्युपलक्षणम्। नाम एतेन जलधरः तोयधरः, अतः जलशब्दस्य अन्ये ये केऽपि पर्यायवाचिनः सन्ति तान् आदायपि अत्र शब्दाः नूतनः निर्मातुं शक्यन्ते इति भावः। तथा हि मेदिनीकोशे तोयधरो मुस्तास् मुस्तास् निषण्णौषधी घने तोयधर मुस्ता सुनिषण्ण औषधी घन, एते एते अन्येऽपि पर्यायशब्दाः दृश्यन्ते इति। ततः अग्रिमः शब्दः कः। तडितवान् इति खलु। हाँ, तद्विषये किं कथं। तडितः सन्ति अस्मिन् मतुप् नाम तदस्यास्त्यस्मिन् इति मतुप्। मतुपः मकारस्य झयः इति सूत्रेण बकारादेशः भवति। तडितवत् इति शब्दः सिद्ध्यति। ततः तडितवान् इति जायते। तडित् इत्युक्ते जलम् अस्ति वा महोदय? विद्युत् लैट्निङ्ग् भवति खलु। ओ तडित् अस्तु अस्तु। हम्म, तत् अग्रे अस्ति वारिदः। वारि ददाति, जलं ददाति। तर्हि वारि उपपदे दाधातोः आतोनुपसर्गे कः इत्यनेन कप् प्रत्ययः इत्यस्य अवशिष्यते। आतो लोपि इति चैतन्येन दाधातोः आकारस्य लोपादिकं कृत्वा वारिद इति शब्दः सिद्धः भवति। ततः विभक्तिकार्ये कृते वारिदः इति जायते। तदनन्तरम् अम्बुभृत्
परन्तु अग्रे किं कथयति तत् पश्यामः। जलद तोयद जलदतोयदादीनामपि उपलक्षणं। हा, तदेव वारिशब्दस्य पर्यायशब्दान् अपि स्वीकृत्य तोयदः जलदः इत्यादयः शब्दाः अपि निर्मातुं शक्यन्ते। तथा हि मेदिनीकोशे जलदो मुस्तके मेघे तोयदो मुस्तके मेघे पुमान् आज्ये नपुंसकम्। नाम एवमेव अन्येषु अर्थेषु अपि, नाम अन्ये शब्दापि मेघार्थे तत्र प्रयुज्यन्ते। इति जलदशब्दस्य मुस्तकम् इत्यपि अर्थः भवति। मुस्तकशब्दस्य अर्थः तु द्रष्टव्यः। मेघार्थे पुमान् आज्ये नपुंसके घृतार्थे एतत् नपुंसकलिङ्गे भवति इति भावः। एतदपि मेदिनीकोशस्य पद्यम्। अम्बुघृत् अम्बु बिभर्ति। हम्म, भ्रिय धातुः भवति अम्बु उपपदे क्विप् जायते। क्विपः सर्वलोपः। अम्बुभृ ततः किमस्ति तत् ह्रस्वस्य पिति कृति तुक् इत्यनेन तुगागमः भवति अम्बुघृत् इति जायते। तदनन्तरम् आम् घनः इति अस्ति खलु अग्रिमः शब्दः। अम्बुघृत् घनः आम् महोदय। जीनूतमुदिरः। घनः इति अस्ति। आम् तो घनविषये कथयति। हन्यते वायुना मेघः वायुना हन्यते अतः सः घनः अस्ति। कथं व्युत्पत्तिः। हन धातुः एव अस्ति। मूर्तौ घनः इति सूत्रेण अप् प्रत्ययः कुत्वं च क्रियते मूर्तौ नाम। तस्य यदा सः कठोरावस्थापन्नः भवति जलमादाय उपृष्ठात् तत्र वायुना तस्य हननं क्रियते तदा मेघः भवति, वृष्टिः भवति। अतः हन धातोः अप् प्रत्ययः कुत्वं च अर्थात् हकारस्य स्थाने घकारः अपि भवति। निपातने मूर्तौ घनः इत्यत्र निपातनवशादेव अतः घनशब्दः सिद्धः भवति। मेदिनीकोशे किं कथ्यते। घनं स्यात् कांस्य तालादि वाद्य मध्यम नृत्ययोः। नाम एवं तस्य पर्याय नाम अन्येपि अर्थाः घनशब्दस्य सन्ति कांस्यादयः। न नाम पुल्लिङ्गे मुस्त अब्द ओघ दार्ढ्येषु। तत्र हम्म, हम्म, हाँ। मुस्त अब्द ओघ दार्ढ्येषु विस्तारे लोहमुद्गरे त्रिषु सान्द्रे दृढे इन्द्रियाणामस्ति एकत्र। नाम एतेपि अत्र अन्ये पर्यायशब्दाः सन्ति इति भावः। अथवा अन्येषु अर्थेषु अपि घनशब्दः भिन्नेषु भिन्नेषु अर्थेषु प्रयुज्यते किञ्च तत्र भिन्न भिन्न अर्थे लिङ्गभेदः अपि अस्ति इति भावः। अग्रिमः शब्दः जीमूतः। जीवनम् अर्थात् जलम् जलमेव जीवनम् इति वदन्ति खलु। मूतम् अर्थात् बद्धम् अनेन मूङ् बन्धने बन्धनार्थकः अत्र धातुः भवति तस्मात् क्तप्रत्ययः भवति कर्मणि क्तप्रत्ययः पश्यन्तु। तर्हि जीवन मुक्त प्रचोदरादीनि यथोपदिष्टम् इत्यनेन जीवन इत्यस्य जी इत्येव अवशिष्यते। एवं खलु। हम्म। अतः जी मूता विभक्तिकार्ये कृते जी मूतः एवं भवति। तर्हि जीवनं बद्धम् अनेन नाम मेघः नास्ति चेत् जीवनं कथं। मेघः एव आनीय
अस्माकं स्थलं प्रति जलं प्रापयति खलु। सर्वे तु सर्वोऽपि जगत् तु समुद्रं प्रति गन्तुं न शक्नोति खलु। समुद्रं गताश्चेत् तत् जलं तु पातुम् अथवा उपयोक्तुं न शक्यते खलु। मेघः समुद्रजलमेव मेघः भूत्वा सर्वत्र आगत्य अस्माकं जीवनं चालयति। तद्विना जीवनं नास्ति। वृष्टिः यदि न भवति तर्हि जलमेव न भवति इति भावः। न च वृक्षादिकम् अन्यत् किमपि भवेत्। अन्यः प्रकारः अपि उक्तः व्युत्पत्तेः। ज्ञानं जीः। कः धातुः? ज्यावयोहानौ सम्पदादित्वात् पिपु। सम्यक्। तत्र पिप भवति ज्या ग्रहि ज्या वै विधिवष्टि इत्यनेन सम्प्रसारणं भवति। यकारस्य इकारः पूर्वरूपं दीर्घश्च भवति। जी इति जायते। सम्प्रसारणाच्च इत्यनेन पूर्वरूपं प्रायः दीर्घं कर्तुमपि सम्प्रसारणाच्च इति एकम् अन्यत् सूत्रमपि अस्ति। तेन दीर्घः भवति इति द्रष्टव्यम्। जी इति जायते। तर्हि जिया, जी शब्दतः जिया वयो हान्य मूतः बद्धः इति वा। वयसः हानिः, वयो हानिः किं विवक्षितं स्यात् द्रष्टव्यम्। वयः नाम आयु, तस्य हानिः तेन बद्धः अस्ति यः सः मेघः इति। तर्हि कस्य वयसः हानिविषये उच्यमानम् अस्ति इति सङ्गतिः चिन्तनीया अत्र। मेघस्य वा अस्माकं वा तद् द्रष्टव्यम्। अग्रे किं कथति? जीमूतः तत्र हैमकोशस्य वाक्यमस्ति। जीमूतः वासने अम्बुदे घोषके अद्रौ हृतिकरे। एवं पर्यायशब्दाः अपि अस्य सन्ति इति उच्यते। ततः अग्रिमशब्दः कः? जीमूत मुदिर। मुदिर वयः शब्द किमिति? नमस्ते प्रश्नः अस्ति पृच्छामि वा? आं महोदय वदतु महोदय। वयः पक्षी भवितुमर्हति वा? वयस्य हानि वयः अनुवाद पक्ष्यर्थे अस्ति वा? तर्हि दृष्टं वा? न न अहं सम्यक् न जानामि। वयहानि इत्युक्ते पक्षी इति भवितुम् अर्हति वा इति प्रश्नः अहं न जाने। न द्रष्टव्यं। वयशब्दस्य आ, पर्यायशब्द अर्थाः के कति इति आलोचनीयम्। अस्तु पक्षी इति अर्थः अस्ति खलु भवति आ, तत्र एतदस्ति खलु शब्दकल्पद्रुमे वयस् शब्दस्य पक्षी इत्यर्थः अपि दत्तः। तस्य हानि कथं भवति इति। हानिः तु तद् द्रष्टव्यम्। पक्षी डयनं कुर्वन् गच्छन् अस्ति, आम् तस्य उपरि तस्य मार्गावरोधं करोति इति किमपि तथा सङ्गतिः भवति वा, अथवा कश्चन पौराणिकप्रसङ्गः तादृशः अस्ति वा, तत् चिन्तनीयम्। यदि एवं व्युत्पत्तिः स्वीकरणीया तर्हि। अन्यथा तु जीवनं बद्धं येन सः जीमूतः। जीवन इत्यस्य जी एव प्रचोदरादित्वात् अवशिष्यते। सः अपि प्रकारः अस्ति। एवं रीत्या प्रकारः द्रष्टव्यः, समन्वयनं द्रष्टव्यम्। हानि इत्यादिकं कथम्। धन्यवादः। आम्, आम्। ततः हम्म, अग्रे मुदिरः इति, मुदिरः इत्येव खलु। मुदिरः इति शब्दः। मोदन्ते अनेन मेघं दृष्ट्वा सर्वेषां हर्षः भवति। मेघः भवति, वृष्टिः भवति, घर्मः न भवति, वातावरणं सम्यक् भवति। तर्हि ईषिमदिमुदि इत्यादि सूत्रद्वारा द्वारा किरच् प्रत्ययः भवति। मुद् किरच्, किरच् इत्यस्य इर अवशिष्यते। कित्वात् लघुपदगुणः न भवति, यथा मुदिर इति शब्दः सिद्धः भवति। हैमकोशे किमुक्तम्?
मुदिरः कामुके मेघे। कामुकजनः सः अपि मुदिरः भवति, मेघः अपि मुदिरशब्दवाच्यः भवति इति। जलमुख तद्विषये महोदय महोदय क्षम्यतां महोदय, अस्मिन् प्रसङ्गे किरच् इति प्रत्यये करनर्थे प्रयुक्तः। आम्, अनेन मुद्बोधन्ते अनेन इति उच्यते। अस्तु, बाहुल्येन इति कारणे उनादि आम् आम् बाहुल्यम्। आम् अस्तु आम्। अस्तु उणादि एव बहुलं नास्ति, सर्वेऽपि कृतप्रत्ययाः बहुलं प्रवर्तन्ते, परन्तु प्रयोगं दृष्ट्वा अस्मादृशाः बहुलप्रयोगं कर्तुं न शक्नुमः। शिष्टप्रयोगाणाम् अन्वाख्यानाय एव बहुलप्रयोगः। अस्माभिः तु पाणिनेः मर्यादायां भाव्यम्। अस्तु। जलं मुञ्चति, मुचिलि मोक्षणे क्विप्, तर्हि जल उपपदे सति क्विप् भवति, ततः क्विपः सर्वलोपः, जलमुच् कुत्वं जलमुक्, क्विपः कित्वात् गुणः न भवति, उकारस्य धातोः उकारस्य लघुपदगुणः न भवति, क्विति च इति उपस्थित्य। धूमः योनि अस्य, धूमयोनिः, एवं तत्र बहुव्रीहि समासः अवगन्तव्यः खलु। यद्यपि शब्दार्णवे मेघास्तु त्रिविधास्तत्र वह्निजा धूमयोनयः, वह्निजा वह्निना जायन्ते, धूमयोनयः सन्ति, निश्वासजाः निश्वासजास्तु जीमूतास्ते ज्ञेयाः जीवरूपिणः, यज्ञजास्तु घनाः घोराः पुष्करावर्तकादयः इति विशेषपरत्वम् उक्तम्। तथापि अन्यत्रापि वृत्तिर्न विरुद्धा इति व्याख्याकारः किमपि अनुसन्धानात्मकं वदति, शब्दार्णवकोशस्य उद्धरणं दत्त्वा वदति। मेघास्तु त्रिविधाः सन्ति, वह्निजाः धूमयोनयः निश्वासजाः। निश्वासः श्वासं यत् स्वीकुर्मः तस्य विपरीतं निश्वासः खलु, न वा? का विवक्षा अत्र शब्दार्णवकोशस्य व्याख्या द्रष्टव्या। जीमूतास्ते ज्ञेयाः जीवरूपेण, नाम एते तु जीवरूपिणः सन्ति। जीवः भवति एतेषु। यज्ञजास्तु, यज्ञात् जायन्ते इति यज्ञजाः, घनाः घोराः, ते घोराः भवन्ति। पुष्करावर्तकादयः, ते पुष्करावर्तकादयः घनाः घोराः सन्ति, के ये यज्ञेन उत्पद्यन्ते। यज्ञात् अपि मेघाः भवन्ति, यज्ञात् भवति पर्जन्यो, पर्जन्यात् अन्नसम्भवः इत्यादिकम् अस्ति खलु गीतायामपि। इति विशेषपरत्वम् उक्तम्, नाम विशेषेण तेषाम् एवम् अर्थाः उक्ताः। तथापि अन्यत्रापि वृत्तिर्न विरुद्धा, नाम तर्हि कथं धूमयोनयः, धूमः योनिः, योनिः नाम जन्मस्थानम् उत्पत्तिस्थानं येषाम्, तर्हि अन्यत्रापि नाम धूमयोनि इति अर्थे अपि वृत्तिर्न विरुद्धा, अर्थवृत्तिः या अस्ति अथवा मेघस्य व्युत्पत्तिप्रकारः सः न विरुध्यते इति। धूमादपि मेघाः जायन्ते इति काचित् विवक्षा अस्ति, शब्दार्णवे एवं रीत्या विवरणमुक्तम् अस्ति, तदानीं अत्र व्याख्याता स्थापितवान्। सम्यक् मान्यः? महोदय, एते सर्वे शब्दाः पुल्लिङ्गे एव। आम्, पुल्लिङ्गे एव अस्तु अस्तु महोदय, सम्पादि गण यः वार्तिकम् अस्ति महोदय, तत् वार्तिकं सम्पदादिभ्यः
क्विप्। सम्पदादिव्यक्तिप् इति यत् वार्तिकम् अस्ति, हाँ, तत् वार्तिकं महोदय स्त्रिय इति अधिकारे अस्ति महोदय। रोग आख्यम नवुल बहुलम सम्पादिभ्य ये गण अस्ति, अ, तस्मिन् गणे सर्वे शब्द स्त्रीलिंगे नो चेत् पुल्लिंगे अपि भवितुमर्हति। आकृतिगणात् लिङ्गान्तरीयाः अपि भवितुमर्हन्ति। अस्तु। सम्पदादिगणः आकृतिगणः। अपि च सम्पदादिभ्यः विहितः क्विप् कृत्, कृत् संज्ञक। कृतस्तु बहुलं प्रवर्तन्ते। कृतो बहुलम् इति सिद्धान्ताविष्करणं भाष्यकारेण कृतमस्ति। अतः पुल्लिङ्गे अपि प्रवृत्तिः भवितुमर्हति, नास्ति क्लेशः। अत्र अभ्रम् इति एकमेव नपुंसकलिङ्गे अस्ति, अन्यत् पुल्लिङ्गे सन्ति सर्वे। सम्यक् मान्यः? महोदय अन्तिम पंक्ति यदस्ति तस्य पुनः प्रतिपादनं करोतु महोदय। तथापि अन्यत्र अपि वृत्ति न विरुद्धा इत्युक्ते अन्यत्रापि नाम धूमः योनिः यस्य इति यः अर्थः उच्यमानः अस्ति, तत्रापि वृत्तिः न विरुद्धा। नाम मेघ शब्दस्य अर्थकथनाय या समासवृत्तिः कृता अस्ति, सा अर्थविरोधेन तिष्ठति, तेनापि मेघः अर्थः गम्यते। यद्यपि एवमेव एतेषु एतेषु मेघासु त्रिविधः सत्र इत्यादि इत्यादि उक्तम्। केचन जीवरूपिणः भवन्ति, केचन तत्र यज्ञाः घोराः घनाः भवन्ति। तर्हि धूमः तस्य योनिः नाम उत्पत्तिस्थानं कथं स्यात् इति काचित् विवक्षा अस्ति। इतोपि विषयः एषः स्पष्टः करणीयः अस्ति, वृत्तिशब्देन किं गृहीतम् अस्ति एतद् अनुमानेन मया तथा अनुमीयते। विस्तरेण तु शब्दार्णवकोशः द्रष्टव्यः। तत्रत्या एषा पङ्क्तिः अस्ति, उक्तं खलु यद्यपि शब्दार्णवे इति। अतः बहु वृत्तिशब्देन अत्र का विवक्षा, वृत्तिशब्दस्य बहवः अर्थाः भवन्ति खलु, वृत्तिशब्देन अत्र का विवक्षा इति इतोपि चिन्तनीयम् अस्ति। महोदय पुनः अत्र विशेष परत्वम् उक्तम्। अत्र परत्व इति शब्देन किं नाम निर-। नाम एषु विशेषपरत्वं नाम एषु शब्देषु एते पराः, एषु अर्थेषु एते पराः निश्चिताः सन्ति। विशेषतया एतेषाम् अर्थस्य निश्चयः उक्तः वर्तते। परशब्दः निश्चयार्थे अपि प्रयुज्यते। अस्तु, अस्तु, तस्य भावः विशेषपरत्वम् इति। धन्यवादः। तथा अस्ति मान्यः। अन्यत् किमपि? तर्हि मङ्गलं कुर्मः। आमीन। यस्य ज्ञानदया सिन्धोरगाधस्य अनघागुं सेव्यतामक्षयो धीरा सश्रीयचामृताय च। तर्हि अस्तु मान्यः। एवञ्च दिग्वर्गस्य एषः षष्ठः पाठः अस्माकं क्रमे जातः। अग्रिमे पाठे अग्रिमं पद्यमादाय उपस्थास्यामहे। तावता नमो नमः। नमः सर्वेभ्यः, भवद्भ्यः, श्रोतृभ्यः शुभदिनम्।